श्री गजवदन दयगुलिसि वागीश्वरि वोलुमे स्मरि सागरशयन न ईशन सूर्यन आगम पूजयरितमात्मरे विनयदलि ना सन्ततसङ्कटसंकुलदी चिन्त्ययी भव मन्त्रविधानदिदेवारवलिसुव सन्तरुणीवति करुणदलिमहामन्त्रक्षते यानि कोडबे कु ದುಷ್ಟ ಗೃಹಗಳ ಕಾಟದಲ್ಲಿ ಕಷ್ಟವ ಪಡೆದೇವು ಬಾಳಿನಲಿ ನಷ್ಟ ಕಳೆದು ಶುಭವದಾಗುವ ತೆರದಲ್ಲಿ ಇಷ್ಟ ಗೃಹಗಳ ತೃಪ್ತಿಯ ಪಡಿಸುತ್ತ ಮಂತ್ರಾಕ್ಷತೆಯ ನೀ ಕೊಡಬೇಕು ദോഷത്തിളിയതലെ ബളലി ദൂ സിരളലി ദൂ ഭൂസുര വര നീ വയദിന്ദരുന്നരസുത്ത മന്ത്രാക്ഷതയ കൊടബേ കു निम्मु पदेशद सुधे योलगे, नम्मनु पालि सिक्रुपे योलगे, धर्मदी कार्मदी लोपवे निसदे, निम्मदी इंदलिना मङ्गलकर व्रतमा भङ्गारदतेरदन्ते सङ्गडनी विद्यम् नडेसिरे वन्दुति पुरोहित श्रेष्ठरे मन्त्राक्षतया कोडबे को नी कोट्ट मन्त्राक्षतया वास्तु पुरुषना मेलिरिसि कुलद हिरियराविनय दे कूड्रिसि सर्वषिरसाष्टाङ्गवगयुत